नाम्बतये नमो नमः उष्णीशने कुलुञ्जानाम्बतये नमो नमः इषुमध्यो धन्वाभिभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यभ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमः भ्योऽश्वपतिभ्यश्च वो नमः नमः आव्याधनेभ्यो विविध्यन्तेभ्यश्च वो नमो नमः कृच्छेभ्यो भ्यश्च वो नमो नमः व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमः गणेभ्यो भ्यश्च वो नमो नमः विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः महद्बुद्धेभ्यः रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यः सङ्ग्रहीभ्यो निषादेभ्यश्च वो नमो नमः इषुकृद्भ्यो भ्यश्च वो नमो नमः मृगजभ्यश्वनेभ्यश्च वो नमो नमः श्वभ्यश्वपदिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपद्दिने च व्युप्तकेशाय च नमः सहस्राक्षाय च नमो गिरिशाय च शिपिविष्टाय च नमो मेढष्टमाय च सुमदे च नमो ह्रस्वाय च वामनाय च नमो बृहदे च परिशीयसे च नमो संवृद्धने च नमो अग्र्याय च प्रथमाय च नमः आशवे चाजराय च नमः शीघ्रियाय च शीभ्याय च नमः ऊर्म्याय च नमः श्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च अपगल्भाय च नमो जघन्याय च बुद्धियाय च नमः प्रतिशर्याय च नमो वर्वर्याय च खल्याय च नमः श्लोक्याय च अवसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेनाय च सुरधाय च नमः शूराय च वविन्धते च नमः वरोधिने च नमः बिल्मिने च कवचने च नमः श्रुताय च श्रुतसेनाय च नमो बिन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृषाय च नमो धूताय च प्रहिताय च नमो चेषुधिमदे च नमस्ते क्ष्णेशवे च युधने च नमः स्वायुधात्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वैशन्दाय च नमः कूप्याय च वत्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईध्रियाय च नमो वात्याय च रेश्म्याय च नमो च नमः शङ्गाय च पशुपतये च नमः उग्राय च नमो अग्रे वधाय च दूरे वधाय च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे